ॐ शन्नो मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या सम्प्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। श्रीहरिं परमानन्दम् श्रीहरिं परमानन्दम् उपदेष्टारमीश्वरम् उपदेष्टारमीश्वरम् व्यापकं सर्वलोकानां व्यापकं सर्वलोकानां कारणं तं नमाम्यहम्। कारणं तं नमाम्यहम्। अपरोक्षानुभूतेः सप्तदशः श्लोकः जातः आसीत्। अष्टादशतः आरप्स्यते। एकवारं सर्वेपि मिलित्वा सहैव द्वादश श्लोकतः आरभ्य उच्चारणं कुर्वन्तु। द्वादशः अस्ति कोऽहं कोऽहं कथमिदं जातं को वै कर्तास्य विद्यते उपादानं किमस्तीह विचारस्तोऽयमीदृशः नाहं भूतगणो देवो नाहं गणात्मा तथा विचारस्तोऽयमीदृशः अज्ञानप्रभवं सर्वं ज्ञानेन प्रविलीयते संकल्पो विविधः विचारस्तोऽयमीदृशः एतयोर्यदुपादानम् एकं सूक्ष्मं व्ययम् विचारस्तोऽयमीदृशः अहमेको विश्वजातः तदहं न प्रसन्देहो विचारस्तोऽयमीदृशः
आत्मा आत्मा विभक्तिर्लोके देहो देहो बहुविरावतः तयोरैक्यं तयोरैक्यं प्रपश्यन्ति प्रपश्यन्ति किमज्ञानमतः परम् परम् आत्मा नियामकश्चान्तर्देहो बाह्यो नियम्यकः तयोरैक्यं तयोरैक्यं प्रपश्यन्ति पश्यन्ति किमज्ञानमतः परम् एवं अस्माभिः विचारस्वयमीदृशः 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 इति वारं वारम् उक्त्वा एवं प्रकारेण विचारः कर्तव्यः इति उक्तम्। इदानीम् अज्ञानविषये कथमेतदज्ञानम् तद्विषये अतः परं किम् अज्ञानं भवितुमर्हति एतदेव अज्ञानम् इति एवं कृत्वा विचारस्येव एषापि एका प्रक्रिया अस्ति। अतः किम् अज्ञानम् अतः परम् किम् अज्ञानम् अतः परम् इति कृत्वा आचार्यः बोधयन्नस्ति। एतस्मात् पूर्वं देहात्मनोः ऐक्यदर्शनम् एतद्यदस्ति तमेव विषयं यदुक्तमासीत् तमेव विषयम् अधिकृत्य पुनः अधिकाधिकं विचारं कर्तुं प्रेरयति आचार्यः। किं तद् यथा कश्चन राजा भवति तस्य मंत्री उत सेनापति इत्यादयः भवन्ति। मन्त्रिणं वा सेनापतिं दृष्ट्वा अयम् अमुकस्य देशस्य अथवा राज्यस्य राजा इति वदति चेत् कीदृशः व्यवहारः अस्ति। तथैव आत्मनः विषये अपि अस्ति। इत्युक्ते यथा राज्ञः उपेक्षा क्रियते तथैव आत्मनः अपि उपेक्षा क्रियते अनात्मानं यदा आत्मत्वेन ज्ञायते अथवा उच्यते। न तथा उपेक्षा अस्माभिः करणीया नैव अपेक्षते। ये वेदांत विचारं कुर्वन्ति तेषां कृते तु विशेषमेतत्। अतः एतं विषयम् अधिकृत्य अग्रिमश्लोके चर्चा क्रियते। श्लोकस्य उच्चारणं कुर्मः एकवारम्। आत्मा नियामकश्चान्तर् देहो बाह्यो नियम्यकः देहो बाह्यो नियम्यकः तयोरैक्यं प्रपश्यन्ति तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम् किमज्ञानमतः परम् आत्मा देहो बाह्यो नियम्यकः तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम् अन्वयः अपि साक्षात् एवमेव वर्तते। आत्मा नियामकः च अन्तर्देहः तत्र आत्मा नियामकः च
अंतरदेहः बाह्यः देहः देहः बाह्यः नियम्यकः आत्मा नियामकः अन्तश्च इति चकारः अन्ते स्वीकरोति आत्मा नियामकः अन्तश्च देहः बाह्यः नियम्यकः तयोः ऐक्यं प्रपश्यन्ति अतः परं किम् अज्ञानम् इति अन्वयः आत्मा इत्युक्ते अहं भवान् भवति स्वात्मनः विषये विचारं कुर्वन्तः स्मः अतः अहम् इत्युक्ते चैतन्यम् आत्मचैतन्यम् इति नियामकः इत्युक्ते नियमनं करोति इति नियामकः अर्थात नियमनकर्ता अंतर्देहश्च अन्तः अथवा अंतर्देहः उभयमपि स्वीकर्तुं शक्नुमः अन्तः इत्युक्ते देहमधिकृत्य देहे अन्तः विद्यमानः इति अन्तः अथवा अंतर्देहः देहे अन्तः वर्तते इति अंतर्देहः एवमपि अर्थः भवति अर्थात देहः देहस्य अन्तः चेत् अन्तः इति एकः भागः भवति इदानीं देहः इत्यारभ्य बहिः बाह्यभागः न तु देहस्य अन्तः पुनः देहात् बहिः एवम् अर्थः करणीयः नास्ति देहः पुनः देहस्य अन्तः एवम् अतः अन्तः अथवा अंतर्देहः इति अंतर्देहः इत्युक्ते देहे विद्यमानः इति अर्थात कः विद्यमानः अस्ति प्रत्यगात्मा प्रत्यक् देहः नाम शरीरं नियम्यः इत्युक्ते नियम्यकः इत्युक्ते नियमने यः भवति सः नियम्यकः अर्थात नियम्यः ककारस्य उपयोगमादिकः अत्र यद् दृश्यते तत् श्लोकस्य मात्रानिमित्तं पादपूर्तिनिमित्तं तस्य अर्थः कः नियम्यः एव नियम्यः बाह्यः इत्युक्ते बाह्यगतः तयोः ऐक्यं प्रपश्यन्ति तयोः अर्थात उभयोः ऐक्यं प्रपश्यन्ति अर्थात तादात्म्यं पश्यन्ति इत्युक्ते द्वयोः मध्ये महान् भेदः अस्ति भृत्यस्वामी इव भेदः अस्ति यथा भृत्यः आदेशपालनं करोति स्वामी आदेशकर्ता अस्ति नियामकः अस्ति द्वयोः मध्ये साम्यं यदि क्रियते तर्हि कः भावः इत्युक्ते साक्षात् मूर्खता एव भवति इति अर्थम् अत्र निर्देष्टुम् इच्छति व्याख्यां पश्यामः पुनर्वैलक्षण्यम् आह पुनर्वैलक्षण्यम् आह इति आत्मा इति संगतिः अस्ति श्लोकस्य आत्मा इति अर्थात आत्मा नियामकश्च इति श्लोकस्य प्रथमपदमस्ति अतः प्रथमपदमेव प्रतीकत्वेन स्वीकृत्य आत्मा इति अयं श्लोकः इति भावः किं तत्र उच्यते वैलक्षण्यम् अर्थात विलक्षणस्य भावः इति वैलक्षण्यं तद्धित प्रयोगः अस्ति वैलक्षण्यं विलक्षणता विलक्षण इत्युक्ते विपरीतं लक्षणं यस्य
द्वयोः स्वरूपभेदः अस्ति। भेदः कीदृशः अस्ति? स्वगतभेदः अस्ति? नैव। कतिविधभेदाः भवन्ति अथवा कतिविधभेदाः भवितुमर्हन्ति? त्रीणि हाँ, भेदाः। के स्वगतभेदः, हम्म, स्वजाति जातिभेदः हाँ, स्वजातीय नहीं सजातीय, तदेव सजातीय, स्वजातीयानां सजातीय। सजातिभेदः, स्वगतः सजातीयभेदः, विजातीयभेदः, विजातीयभेदः। विजातीयभेदः इति त्रिधा भेदः भवितुमर्हति। सजातीयः, विजातीयः, स्वगत च इति, स्वगतभेदश्च इति वयं द्रष्टुं शक्नुमः। सजातीयः इत्युक्ते किम्? सजातीयः इत्युक्ते समानजातीयः इति। उदाहरणं यथा देवी प्रसादः ब्राह्मणः, हरिप्रसादः अपि ब्राह्मणः, द्वौ पृथक् पृथक् स्तः, द्वौ अपि ब्राह्मणौ, द्वयोः समाना जातिः इति सजातीयः। यथा मनुष्येषु तथैव पशुषु पक्षिषु एतेषु सर्वेषु अपि एवं जातिगत भेदः यः भवति, परन्तु जातिगत भेदेषु जातिस्तु समाना एव, जात्यन्तर्गत उपाधि भेदेन भिन्न भिन्नाः इति एकविधम्। द्वितीयं किमस्ति? विजातीयः। यथा ब्राह्मणः क्षत्रियः। इदानीं ब्राह्मणः क्षत्रियः इत्यत्रापि यदि मनुष्यजातिं स्वीकुर्मः तर्हि द्वौ अपि समानौ, समानजातीयः, परन्तु किंचित सूक्ष्मतया यदि अवलोक्यते तर्हि ब्राह्मणश्च क्षत्रियश्च इति ब्राह्मण क्षत्रियत्वेन अर्थात् ब्राह्मणत्वेन क्षत्रियत्वेन जातिभेदः भवति। तथैव मनुष्येषु यदि स्त्री पुरुष रूपेण भेदं पश्यामः तर्हि सः भेदः। एवं जातिगत भेदः भिन्न भिन्न रूपेण एतं भेदं द्रष्टुं शक्नुमः। आत्मनः का जातिः? आत्मा न ब्राह्मणः न च क्षत्रियः न वैश्यः, अतः नाहं ब्राह्मणः नाहं क्षत्रियः नाहं वैश्यः नाहं शूद्रः, अहं सच्चिदानंद स्वरूपः, नित्य शुद्ध बुद्ध मुक्त स्वभावः इति आत्मनः विषये आत्मनः स्वरूपम् अस्ति। एवं जातिगत भेदः एतादृश भेदम् अधिकृत्य एते सर्वे ये भेदाः सन्ति तान् भेदान् पश्यामः चेत् सजातीय भेदः अपि आत्मनि न भवति। आत्मा एकः ब्राह्मणः, पुनः द्वितीयः ब्राह्मणः, तृतीयः ब्राह्मणः, चतुर्थः ब्राह्मणः इति एकः द्वितीयः तृतीयः इति तस्य तस्य उपाधिदृष्ट्या भेदः अस्ति। आत्मा तु सर्वेषु एकः एकमेव चिद्घन चैतन्यम्। अतः आत्मा न तथा पृथक पृथक ब्राह्मण रूपेण जातः, आत्मा तु एकः एव। एवं सजातीय भेदः अपि नास्ति।
तथैव विजातीयभेदः अपि नास्ति। विजातीयभेदः यथा आत्मा स्त्री अस्ति पुरुषः नास्ति, अथवा पुरुषः अस्ति स्त्री नास्ति, अथवा आत्मा पुरुषः अस्ति स्त्री अस्ति, तर्हि आत्मस्य स्त्रीत्वम् आत्मस्य पुंस्त्वम् इति नैव। आत्मा तु एकः एव। स्त्रीत्वं पुंस्त्वम् इत्यादि ये भेदाः सन्ति देहान्तर्गत भेदाः सन्ति। अतः आत्मनि न विजातीयः भेदः, न सजातीयः न विजातीयः। इतोपि अन्यः एकः भेदः, सः कः? स्वगतभेदः भवितुमर्हति। यथा देहः अस्ति, देहे हस्तौ स्तः, पादौ स्तः, शिरः अस्ति, उदरमस्ति इत्यादि देहस्य अंगानि सन्ति। हस्तयोर्मध्ये वामहस्तः दक्षिणहस्तः, वामहस्ते पञ्चाङ्गुल्यः, दक्षिणहस्ते अपि पञ्चाङ्गुल्यः, अंगुलीषु नखाः सन्ति। एवं भेदं पश्यामः तर्हि एकैकस्य स्वगतभेदाः अपि बहवः सन्ति। अतः आत्मनि तादृशभेदाः अपि न संभवन्ति, न सन्ति। तस्मात् आत्मा त्रिविधभेदशून्यः इत्युक्ते सजातीयभेदरहितः, विजातीयभेदरहितः, स्वगतभेदरहितः। अतः आत्मनः विलक्षणता कस्मात्? अनात्मनः। अनात्मा सर्वभेदयुक्तः, अनात्मनि एव सर्वे भेदाः। अतः आत्मनः एतद्यद् वैलक्षण्यं तदेव वैलक्षण्यं विचाराय प्रस्तौति आचार्यः। आत्मा नियामकश्चान्तर्देहो बाह्यो नियामकः इति। उच्चारणं कुर्मः। आत्मा नियामकः नियन्ता, आत्मा नियामकः नियन्ता च पुनः अन्तः पञ्चकोशान्तरः, पुनः अन्तः पञ्चकोशान्तरः देहस्तु नियम्यः सन् बाह्यः, देहस्तु नियम्यः सन् बाह्यः तयोः ऐक्यम् इति। उत्तरार्धं व्याख्यातम् उत्तरार्धं व्याख्यातम् एवम् अग्रे अपि ज्ञेयम्। आत्मा नियामकः। नियामकः इत्युक्ते नियन्ता, नियमनकर्त्री। किमर्थम् आत्मा नियामकः इति उच्यते? आत्मनः कारणात् एव सर्वः अपि सर्वं व्यवहर्तुं शक्नोति। यद्यपि आत्मनि व्यवहारः नास्ति, आत्मा तु अव्यवहारी अव्यवहार्यश्च, स्वयं व्यवहारं न करोति, पुनः आत्मना सह कोऽपि व्यवहारं, कोऽपि अन्यः अपि व्यवहारं कर्तुं न शक्नोति। अव्यवहार्यः। अथवा आत्मनः परस्परम् अदलाबदली चेंज अपि कर्तुं न शक्यते। इत्युक्ते अहं किंचित आत्मानं ददामि, भवान् किंचित मत्तः मह्यं ददातु, अथवा किंचित अन्यस्मै ददातु। अनात्मनि संभवति। यथा यकृतदानं भवति, लीवर दानं कर्तुं शक्यते। अहं किंचित ददामि, एतस्मात् भवतः कार्यं भविष्यति। अर्थात् मत्तः किंचित यकृतं स्वीकरोति, लीवर स्वीकरोति, भवतः अपि पुनः जीवितं भविष्यति। अथवा मम समीपे किडनी द्वयमस्ति, एकं ददामि। एवं व्यवहारः संभवति, परन्तु कुत्र? अनात्मनि, न तु आत्मनि। अतः आत्मा कीदृशः अस्ति? व्यवहार्यः नास्ति, परन्तु आत्मानं विना
व्यवहारः न सम्भवति। उदाहरणं यथा यकृतदानमिति उक्तं, कस्यचित् लिवर फंक्शन कार्यं न करोति, गतं नष्टम्, अतः वैद्याः सूचयन्ति यदि किञ्चिदपि एकं खण्डम् अन्यस्य प्राप्यते तर्हि अहं संयोजयामि, एषः जीवितः भविष्यति, पुनः तत्र निर्माणं भविष्यति, तस्मिन् स्वयं सामर्थ्यमस्ति, एवं वदति। अस्तु, इदानीं जीवितः कश्चन दातुं सिद्धः नास्ति, सद्य एव कश्चन मृतः, तस्य स्वीकुर्मः, कार्यं भविष्यति न भविष्यति। यावत् कालपर्यन्तं तस्मिन् सूक्ष्मदेहस्य सञ्चारः अस्ति, इत्युक्ते प्राणाः सन्ति, तावत् कालपर्यन्तं तस्य योग्यता भवति। अथवा तस्मिन् अनात्मनि यावत् कालं यद्यपि सूक्ष्मदेहः निर्गतः परन्तु तस्मिन् चैतन्यं नास्ति इति न, चैतन्यं तु अस्ति, परं सूक्ष्मदेहादेव तस्य कार्यं भवति। सूक्ष्मदेहः तु निर्गतः, सामान्य चैतन्यं वर्तते, अतः सामान्य चैतन्यं तु किमपि न करोति, न तस्य प्राणनं सामान्य चैतन्येन सामान्य चैतन्यं करोति। प्राणनं प्राणादि सर्वाः क्रियाः तु आभास चैतन्य द्वारा एव भवति, अर्थात् सूक्ष्मदेह द्वारा एव संभवति। एवं स्थितौ किं तेन कार्यं, किंचित् कालं यावत् आत्मनि अनात्मनि, इत्युक्ते तस्मिन् यकृते एतस्य पूर्व आभास चैतन्यस्य औष्ण्यम् इतोपि किंचित् वर्तते, किंचित् कालं स्थातुं शक्नोति। अतः तस्य रक्षणं कृत्वा विज्ञानमपि सैन्स् अपि उपयोगं कर्तुं शक्नोति। परन्तु एकः कालः गतः चेत् सैन्स् अपि किमपि कर्तुं न शक्नोति। कारणं किं? यतोहि आत्मचैतन्यं तद्यत् आभास रूप आत्मचैतन्यं नास्ति। अतः आभास रूप आत्मचैतन्यम् इत्युक्ते अर्थात् चिदाभासः अपि मूलतः तु परमात्म चैतन्यमेव। अतः परमात्म चैतन्यं विना अनात्मनः एकः अपि भागः अंशः कार्यं कर्तुं नार्हति। यद्यपि जीवात्मा इत्युक्ते सूक्ष्म शरीरं देहात् निर्गच्छति, तदानीमपि तस्य निर्गतस्य सूक्ष्मदेहस्य जीवस्य तादात्म्यं पूर्वदेहे किंचित् कालम् आंशिकत्वेन तिष्ठति। अतः तदेव तस्मिन् औष्ण्यम् इति अवगन्तुं शक्नुमः सामान्य भाषया। अतः तया दृष्ट्या यदि तदपि निर्गतं चेत् तस्मिन् देहे शक्तिः न भवति। अतः मृतदेहः तस्य अंगं स्वीकृत्य यकृतं स्वीकृत्य अन्यः कश्चन जीवितः भवेत् इत्यपि नैव सम्भविष्यति। अतः यकृत कार्यार्थम् अपि मूलं किमस्ति? चैतन्यम् आत्मा, तस्य उपस्थितिः तद् भवेत् इति। अतः तस्य अपि नियामकः कः अभवत्? आत्मा एव। एवं सर्वत्र अस्माभिः अवगन्तव्यम्। मनुष्यः यावत् कालं जीवते कर्तुं शक्नोति, यदा मृतः किमपि कर्तुं न शक्नोति। अतः तस्य चैतन्यमेव तस्य देहस्य एतद् यत् चैतन्यं तदेव तस्य सर्वव्यवहारस्य कारणं। यद्यपि चैतन्यं स्वयं व्यवहारकर्ता नास्ति, कर्तृ नास्ति, तथापि अतः आत्मा नियामकः इति उच्यते। नियामकः, नियन्ता। अन्तःस्थित्वा
नियमति नियमयति अर्थात नियमनं करोति इति अंतर्यामी, यमयति इति अंतर्यामी, अंतर्यामी तस्मादेव उच्यते। अतः अयम आत्मा मूलतः यमयति, नियमनं करोति। तस्मात् यदि शब्देन किमपि वक्तव्यं तर्हि किं वदामः? आत्मा नियन्ता इति। नियन्ता इत्युक्ते नियामकः। आत्मा नियामकश्च, चकारः दत्तः अस्ति। चकारस्य किं प्रयोजनं, कः अर्थः? अतः अत्र व्याख्यायां निर्दिशति चकारस्य अपि अर्थः अस्ति। चकारः अत्र केवलं पादपूर्त्यर्थं नास्ति। च इत्युक्ते पुनः, पुनः इत्युक्ते अन्तः पंचकोश, अन्तः, अन्तः इत्युक्ते पंचकोशान्तरः। पंचकोशाः सन्ति, पंचकोशेषु अन्तरतमः। यथा पंचकोशाः के इति? प्रथमः कः कोशः? अन्नमयः अन्नमयः अन्नमयः, प्राणमय कोश, मनोमय कोश, आनन्दमय, विज्ञानमय कोश, आनंदमय कोश। आनंदमय कोशः, पंचकोशाः सन्ति। अतः अन्नमय कोशे चैतन्यं परमात्मा ब्रह्म, अन्नमय कोशतः परे अपरः कोशः अस्ति प्राणमयः कोशः। प्राणमय कोशः अन्नमय कोशात् परे चैतन्यम् आत्मा इति चिन्तयामश्चेत् प्राणमयः कोशः आत्मा इति अभवत्। तत्रापि विचारे कृते सति प्राणमय कोशात् अपि परे आत्मा वर्तते। यदि प्राणमय कोशात् परे कः कोशः अस्ति? मनोमय कोशः अस्ति। तर्हि मनोमय कोशः आत्मा इति भवति। पुनः यदा विचारः क्रियते तदा मनोमय कोशात् परे अपि आत्मा तु तस्मादपि परे वर्तते, मनोमय कोशादपि परः। अतः तस्मात् परः कः कोशः? विज्ञानमय कोशः अस्ति। अतः विज्ञानमय कोशः आत्मा इति। पुनः यदा विचारः क्रियते न विज्ञानमय कोशात् अपि परे एकः कोशः अस्ति, तर्हि सः आत्मा स्यात्। अतः आनंदमय कोशः आत्मा इति। अनन्तरं पुनः विचारेण ज्ञातम् इति यत् न आत्मा तु इतोपि परे वर्तते। इतोपि परे वर्तते इत्युक्ते आनंदमय कोशादपि परः। तर्हि आनंदमय कोशादपि परः इत्युक्ते इदानीम् आनंदमय कोश अनन्तरम् अन्यः कोशः तु नास्ति। अतः पंचकोशेभ्यः परः आत्मा। एवं पुनः अन्तः इति कथनस्य तात्पर्यं किम् अभवत्? इतोप्यन्तः, इतोप्यन्तः, इतोप्यन्तः इति विचारेण अन्ततो गत्वा आत्मा एतेभ्यः सर्वेभ्यः, इदानीम् अन्तः इति ज्ञातव्यं चेत् सूक्ष्मत्वं ज्ञातव्यं, सूक्ष्मतायाः तारतम्यत्वं ज्ञातव्यम्। यतोहि वायुः अपि सूक्ष्मः उच्यते। पश्यामः चेत् जलमपि यथा स्थूलं दृश्यते तथैव वाष्पीभूतं जलं सूक्ष्मं भवति। एवं सूक्ष्मतायामपि तारतम्यं भवति। अतः यथा पृथ्वी स्थूला अस्ति तर्हि पृथिवी यथा स्थूला वर्तते तथा जलं स्थूलं नास्ति। पृथिव्याः अपेक्षया जलं किञ्चित् सूक्ष्मं भवति, परन्तु जलमपि स्थूलमेव। जलस्य अपेक्षया अग्निः, अग्निः अपि सूक्ष्मः वर्तते, परन्तु अग्निः अपि स्थूलः अस्ति। एवं अग्नेः अपेक्षया वायुः सूक्ष्मः, परन्तु आकाशदृष्ट्या पश्यामः चेत् वायोः अपेक्षया आकाशः अधिकः सूक्ष्मः भवति। वायुः यद्यपि सूक्ष्मः, अतः आकाशः सूक्ष्मः। आकाशादपि यदि परे
एवं कोशदृष्ट्या पश्यामः अन्नमयकोशः सर्वेषां साक्षात् इत्युक्ते एतद् प्रत्यक्षमस्ति, परन्तु अन्नमयकोशात् परे यः प्राणमयकोशः अस्ति सः प्राणमयकोशः न तथा साक्षात् यथा अन्नमयकोशः देहः यथा दृश्यते एवं देहात् परे अन्नमयकोशात् परे प्राणमयः इत्युक्ते अन्नमयकोशापेक्षया सूक्ष्मम्। यदि अन्नमयकोशः आत्मा न एतस्मात् परे आत्मा तर्हि प्राणमयः आत्मा इति। एवं प्राणमयानन्तरं मनोमयः, तदनन्तरं विज्ञानमयः, तदनन्तरम् आनन्दमयः। अतः उत्तरोत्तरं सूक्ष्मत्वं यत् दृश्यते एवं ततोऽप्यन्तः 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 यतः आत्मनः विषये उच्यते सुसूक्ष्मः। आकाशः सूक्ष्मः परन्तु आत्मा सुसूक्ष्मः। एवं पंचकोशान्तरः इति स्पष्टम्। इत्युक्ते देहः देहेषु त्रिविधदेहः अभवन्। स्थूलदेहः, तस्मात् परे सूक्ष्मदेहः, तस्मात् परे कारणदेहः। एवं त्रिभ्यः देहेभ्यः अपि परे कः आत्मा। अतः देह विषये नियमनं भवति। देहात् परे यः सर्वदेहेभ्यः परे यः आत्मा सः एव, अर्थात तस्य उपस्थिति मात्रेणेव एतेषां कार्यमस्ति। अतः शाब्दिक दृष्ट्या पश्यामः चेत् सः एव नियामकः भवति। स्पष्टम्। अतः नियामकः तर्हि अनात्मा पूर्णतया नियम्यः इति स्पष्टं भवति। तदेव अत्र वदति देहस्तु नियम्यः, अर्थात देहः नियम्यः वर्तते। नियम्यः सन्, नियम्यः अस्ति, नियम्यः सन् अन्तः अस्ति उत बाह्यः अस्ति। यथा प्राणमयकोशः अन्नमयकोशात् अन्तः वर्तते, परं प्राणमयकोशः अपि नियम्यः। अतः रक्तचापार्थं गुलिका स्वीक्रियते न्यूनीकर्तुं। मनोमयकोशः तस्मात् परे अस्ति, अतः मानसिक रोगार्थमपि गुलिका अस्ति। आहत्य अत्र गुलिका इति विषयः नास्ति, द्रष्टव्यं किम् इत्युक्ते तत्सर्वं नियम्यं वर्तते। सर्वेषामपि नियामकः तु आत्मा एव इति। अतः नियम्यः देहः बाह्यः। एतावत् स्पष्टमस्ति। तथापि वयं किं पश्यामः? पश्यतु, मम आदेशपालनं करोतु, मम आदेशः एव पालनीयः, अहं यत् वदामि तदेव कर्तव्यम्। यदि सर्वः अपि अहङ्कारेण तिष्ठति, मां विना अत्र किमपि कार्यं न भविष्यति, अहङ्कारेण तिष्ठति, सः तथा अहङ्कारं करोति यथा सूर्योदयः एव न भविष्यति। कथम् एतत् तादात्म्यं प्राप्य आत्मना सह अनात्मानं स्थापयित्वा स्वात्मानं पश्यति। स्वयं तु आत्मा परन्तु अनात्मना सह पश्यति। अतः तयोः ऐक्यं प्रपश्यन्ति। प्रपश्यन्ति इत्युक्ते आचार्यः स्वयं तु न पश्यति परन्तु वयं पश्यामः, अतः सः किं वदति? प्रपश्यन्ति। यदि वयम् आचार्य सदृशं पश्यामः तर्हि प्रपश्यन्ति इति सम्यक् अस्ति, जनाः प्रपश्यन्ति,
परमहं तु न प्रपश्यामि। परन्तु अत्र किं वक्तव्यं? वयं सर्वेपि प्रपश्यामः। स्पष्टं? वयं प्रपश्यामः। एतत् किमस्ति? बुद्धिमत्ता अस्ति अथवा मूर्खता अस्ति? अस्मात् परं का अपरा मूर्खता? एतत् महामूर्खत्वम् एतदेव अस्ति। एषा एव महामूर्खता। आचार्यः वदति अयि भोः एषा एव महामूर्खता इति। स्पष्टम्? आचार्यः वदति एतस्मात् पूर्वम् इत्युक्ते 17 श्लोके यदा आत्मा विनिष्कलः केकः देहः वोभिरावृतः इति एतस्य श्लोकस्य व्याख्याम् अहं कृतवान् आसम्, तदा किम् अज्ञानमतः परम् इत्यपि उक्तवान् आसम्। अतः तयोः ऐक्यम् इति उत्तरार्धं व्याख्यातम्। उत्तरार्धं तयोः ऐक्यं प्रपश्यन्ति इति पूर्वश्लोकेऽपि किमासीत्? तयोरैक्यं प्रपश्यन्ति। एतस्मिन् श्लोके किमस्ति? तयोरैक्यं प्रपश्यन्ति। किमज्ञानमतः परम्? अतः पूर्वं यद् व्याख्यातं तद् इदानीमेव व्याख्यातम्। अहं चिन्तयामि भवन्तः विस्मृतवन्तः न स्युः, अतः तदेव स्मरन्तु इति। अतः तयोः ऐक्यमिति उत्तरार्धं व्याख्यातं। श्लोकस्य उत्तरार्धं तस्य व्याख्या कृता। आचार्यः वदति केवलम् अत्रैव न, अग्रिमश्लोकेषु अपि केषुचित् श्लोकेषु एवमेव आगमिष्यति। अतः यत्र यत्र एवमेव आगच्छति तत्र तत्र एषा एव व्याख्या कॉपी पेस्ट करणीया, अवगन्तव्यमिति। अतः एवमेव अग्रे अपि ज्ञेयं ज्ञातव्यमिति। अस्तु, इदानीम् आत्मनि नियन्त्रि नियम्य भावः प्राप्तः। आत्मा नियंता अस्ति, देहः नियम्यः। अतः आत्मनि नियन्त्रि नियम्य भावः प्राप्तः। नियम्यः अस्ति चेतेव नियन्ता भवति खलु। यदि नियम्यः नास्ति तर्हि नियन्ता कथम्? यथा जगति बहवः सन्ति, विवाहः न अभवत्। यदि विवाहः न जातः चेत् पतिः इति वक्तुं शक्यते अथवा पत्नी इति वक्तुं शक्यते? न शक्यते। पतिः भवितुं विवाहस्य आवश्यकता भवति, पत्नी भवितुं विवाहस्य आवश्यकता भवति। तथैव पत्नी अस्ति, विवाहः अभवत्, परन्तु पुत्रः नास्ति, तर्हि पिता भवितुमर्हति वा? एवमेव कश्चन वदति अहं तु राजा अस्मि, किमपि करोमि, भवान् कः इति। परन्तु राज्यमस्ति वा? हाँ, राज्यमस्ति। किं राज्यं? मनोराज्यम्। अतः भवान् स्वमनसः यत् राज्यं वर्तते तस्य राजा अस्ति, परन्तु जगतः राजा तु नास्ति एव। अतः राजा इति ज्ञापयितुं वाचयितुम् अथवा वक्तुमपि राज्यस्य अपेक्षा भवति। एवमेव यदि राज्यमस्ति, राजा इति उक्तः, तर्हि तस्मिन् राज्यम् अधिकृत्य राजा इति पदप्रयोगस्य अर्थम् अर्थात् भावं पश्यामः चेत् राज्य राजभावः भवति। अर्थात राजा च राज्यं च। एवमेव अनात्मानम् अधिकृत्य आत्मनः सह तादात्म्यं प्राप्य तदानीमेव अत्र अयं भावः भविष्यति। कः? नियम्य नियामक भावः। अर्थात एकः नियम्यः अस्ति चेतेव नियामकः सम्भवति। एवं चेत् आत्मनि नियम्य नियामक भावः अर्थात नियंत्रि नियम्य भावः प्राप्तः खलु। पुनः अन्तः वर्तते बहिः वर्तते इत्यपि उक्तम्। एकः अन्तः एकं बहिः। अतः एवं पश्यामः चेत् आन्तर्बाह्य भावः अपि
परन्तु अयं भावः औपाधिकः, उपाधिदृष्ट्या एव एवं पदव्यवहारः सम्भवति, न तु वास्तविकः इति अग्रिमश्लोके निरूपणस्य अभिप्रायः अस्ति। अग्रिमश्लोकं पश्यामः। आत्मा ज्ञानमयः पुण्यो ज्ञानमयः पुण्यो देहो मांसमयो शुचिः देहो मांसमयो शुचिः तयोरैक्यं प्रपश्यन्ति तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम् किमज्ञानमतः परम् आत्मा ज्ञानमयः पुण्यो देहो देहो मांसमयो शुचिः तयोरैक्यं प्रपश्यन्ति किमज्ञानमतः परम् अन्वयः अपि साक्षादेव अस्ति। आत्मा ज्ञानमयः पुण्यः, देहः मांसमयः अशुचिः, तयोः ऐक्यं प्रपश्यन्ति, अतः परं किमज्ञानम् इति। आत्मा इति तदेव प्रत्यक्षचैतन्यं, प्रतिशब्दम् अर्थः द्रष्टव्यः चेत् आत्मा इति प्रत्यक्षचैतन्यमेव, अर्थात् अहम्, अस्माकं सर्वेषां कृते वयम् अहम् इति व्यवहारं कुर्मः, अहम् एव आत्मा इति। परन्तु अहम् इति कथं पश्यामः, तस्मिन् विषये एव अत्र चर्चा प्रचलति। अतः आत्मा इत्युक्ते प्रत्यक्षचैतन्यं, ज्ञानमयः। ज्ञानमयः मयट् प्राचुर्ये इति प्रयुज्यते, अर्थात प्रचुर मात्रायां यत् भवति तत्र पुनः स्वरूपेपि प्रयुज्यते। उदाहरणं यथा किंचन कश्चन पदार्थः अस्ति, धातुः अस्ति, तस्मिन् सुवर्णं मेलयामः, कतिचन प्रतिशतं सुवर्णं तत्र भवति, परन्तु 100% सुवर्णं तु नास्ति। अतः सः धातुः प्राचुर्ये मयट् प्रत्ययस्य प्रयोगे सुवर्णमयः इति उच्यते। यथा राम वनवास समये, रामस्य वनवासकाले चित्रकूटेन तत्र दंडकारण्ये नासिक क्षेत्रे शूर्पणखायाः रोदनानन्तरं रावण अर्थात् करदूषणादीनां समाप्त्यनन्तरं रावणः एकं राक्षसं दैत्यं प्रेषितवान्, यः मायावी आसीत्। मायया देहस्य निर्माणं कृतवान्। कः सः, कस्य निर्माणं कृतवान् इति, अर्थात् एकस्य मृगस्य। सः मृगः सुवर्णस्य आसीत् वा नैव, परन्तु तस्मिन् सुवर्णस्य चाकचिक्यस्य प्राचुर्यं, प्रचुरता दृश्यते स्म, अतः सुवर्णमयः इति उच्यते। जलादिविषये अतः भवति। जले यदि किंचित् शर्करां स्थापयामः तर्हि किंचित् मधुरम् अस्ति, परन्तु शर्करामयं प्राचुर्ये अर्थात् अधिका शर्करा इति। एवं मयट् प्राचुर्ये भवति। परन्तु यदि केवलं शर्करा एव अस्ति तर्हि
स्वरूपतः शर्करा एव अस्ति, परन्तु तत्रापि मधुमयम् इत्युच्यते। 100% सुवर्णं चेत् 100% सुवर्णं चेत् सुवर्णमयम् इति उच्यते। अतः मयट् प्रयोगः, मयट् शब्दस्य प्रयोगः स्थानद्वयेपि स्वरूपकथने अपि प्राचुर्ये अपि उच्यते। अतः प्राचुर्ये इति वक्तव्यं भवति। ज्ञानमयः किम् आत्मनि ज्ञानस्य प्रचुरता वर्तते अथवा आत्मा स्वरूपतः ज्ञानमस्ति। आत्मस्य आत्मनः चैतन्यस्य स्वरूपं ज्ञानमस्ति अथवा आधिक्यमस्ति ज्ञानस्य, तर्हि स्वरूपतः भवति। अतः अत्र मयट् प्राचुर्ये नास्ति, स्वरूपे अस्ति तस्य। ज्ञानमयः आत्मा। पुण्यः, तो ज्ञानमयः इत्युक्ते ज्ञानस्वरूपः। पुण्यः, पुण्यः इत्युक्ते किं? पुण्यः अर्थात् शुभः। देहः इत्युक्ते शरीरम्। मांसमयः, मांसमयः इत्युक्ते अत्र मांसस्य प्राचुर्यं वर्तते। मांसमयः, मांसमयः इत्युक्ते देहे केवलं मांसमस्ति वा? रुधिरमपि अस्ति, मज्जापि अस्ति, अस्थिरपि अस्ति, परन्तु मांस तत्र एतेषां पदार्थानां दृष्ट्या मांसमेव अधिकं दृश्यते। अतः मांसमयः इति उच्यते। मांसमयः। अशुचिः इत्युक्ते अपवित्रः। तयोः ऐक्यं प्रपश्यन्ति। एतस्य शब्दशः अर्थं वयं पूर्वं दृष्टवन्तः। इत्युक्ते आत्मा ज्ञानस्वरूपः अस्ति, पुण्यरूपः अस्ति अर्थात् शुभः अस्ति। एतस्मादेव यत्र यस्मिन् गृहे, यद्यपि गृहे बहवः भवन्ति, परन्तु यस्मिन् गृहे स्वच्छता अस्ति, पुनः सर्वेपि स्वच्छाः सन्ति। केवलं गृहमेव स्वच्छं न, बहूनां गृहं तु स्वच्छं भवति, परन्तु तेषां स्नानस्य भगवान् जानाति एव, स्नानं कदा कुर्वन्ति। तेषां भोजनस्य भगवान् एव जानाति, अथवा ते स्वयं जानन्ति किं किं खादन्ति। अतः गृहं यद्यपि स्वच्छं परन्तु पवित्रम् अस्ति इति वक्तुं न शक्यते। अतः पावित्र्यम्। एवं देहः यद्यपि स्नानादि द्वारा स्वच्छः भवति, सम्यक् अस्ति, परन्तु पवित्रः अस्ति वा इति पावित्र्यं तु नास्ति। यतोहि अशुचिः तत्र भवति। तदेव वदति पुण्यः, अर्थात् आत्मनि न तथा। आत्मा तु पुण्यः, पुण्यः एव अर्थात् शुभः। देहः कीदृशः अस्ति? मांसमयः। देहे अपि यथा आत्मनि ज्ञानमयत्वं दर्शितं, तथैव देहे अपि मयट् अस्ति, परन्तु प्राचुर्ये अस्ति। कथं? मांसमयः अस्ति, अशुचिः, अपवित्रः इति। तयोः ऐक्यं प्रपश्यन्ति। तयोः मध्ये ऐक्यं वयं पश्यामः खलु। अतः तयोः ऐक्यं प्रपश्यामः। अस्माकं कृते एव स्वयमेव प्रश्नः करणीयः। अयि भोः प्रसाद, अयि भोः शङ्करराव, अयि भोः सोनाली, अयि भोः जयन्ती, वद अतः परं किम ज्ञानम्? ज्ञानम् अतः परं। व्याख्यां पश्यामः। अन्यदपि वैलक्षण्यम् आह। अन्यदपि वैलक्षण्यम् आह। आत्मेति आत्मेति आत्मा ज्ञानमयः आत्मा ज्ञानमयः प्रकाशरूपः प्रकाशरूपः अतः एव पुण्यः अतः एव पुण्यः शुद्धः शुद्धः देहस्तु मांसादि विकारवान्
देहस्तु मांसादिविकारवान् अतः एव अशुचिः अतः एव अशुचिः एतेन आत्मनः स्थूलदेहोऽपि एतेन आत्मनः वैलक्षण्यमुक्तं भवति। वैलक्षण्यमुक्तं भवति। तयोः ऐक्यम् इत्यादि पूर्ववत्। तयोः ऐक्यम् इत्यादि पूर्ववत्। अन्यदपि वैलक्षण्यम् इत्युक्ते पूर्वं यत् वैलक्षण्यम् उक्तमासीत् ततोपि अन्यत् वैलक्षण्यम् इदानीं निर्दिशति। किं तद्? आत्मा ज्ञानमयः। ज्ञानमयः इत्युक्ते प्रकाशरूपः। ज्ञानं प्रकाशः। अतः बहुवारं यदा वदन्ति यदि न अवगतं तर्हि तस्य मुखं बहु द्रष्टुमिव भवति, परन्तु यदा सः अवगच्छति यस्मिन् काले तदा तस्य मुखं बहु प्रसन्नं भवति। तदा सः किं वदति? इदानीं लैट् अभवत्। तस्य ट्यूब् लैट् कार्यं न करोति। किं ट्यूब् लैट् न प्रज्वलितं किल इति प्रश्नः क्रियते पुरतः। किं भोः ट्यूब् लैट् न अभवत् इत्युक्ते एतस्य अर्थः न ज्ञातः, प्रकाशः न अभवत्। अतः ज्ञानम् एव प्रकाशः। इदानीं प्रकाशः कुतः कुतः प्राप्यते? सूर्यतः प्राप्यते, चन्द्रतः प्राप्यते। एते पूज्याः। इतोपि एतेषां मूलं किम्? अग्निः। अतः अग्निः इति, अग्निः इत्युक्ते कथनेन सह एव पावित्र्यं तस्य अस्ति। अग्निः सर्वं पावं करोति, पवित्रं करोति। अतः अग्निः प्रकाशकः, शुभ्रः, पवित्रः इति। तद्वत् आत्मा प्रकाशकः, ज्ञान प्रकाशेन सर्वमपि प्रकाशयति। अतः आत्मा ज्ञानमयः इत्युक्ते प्रकाशरूपः। अतः एव पुण्यः। तस्मात् आत्मा पुण्यः वर्तते। पुण्यः इत्युक्ते शुद्धः। देहस्तु मांसादि विकारवान्। देहः कीदृशः अस्ति? मांसादि विकारयुक्तः। विकारम् अस्य अस्ति इति विकारवान्। विकारवान्। अतः एव अशुचिः। विकारः तु अशुचिरेव वर्तते, नष्टं भवति, दुर्गन्धिं करोति, अर्थात् तत्र विकृतं भवति। विकारः एव विकृतं भवति। अतः तस्मात् देहविषये, तस्य देहविकारविषये किं वदामः? एकं दिनं स्नानं न करोति चेत् कथं भवति? भवन्तः शैत्यप्रदेशे सन्ति, तत्र तु शैत्यमस्ति, अतः एकं दिनं स्नानं न कृतं चेत् कदाचित् देहस्य आलस्यं पूर्णतः न गतं स्यात्, परन्तु देहे दुर्गन्धिः न भवेत्। परं भारतम् आगत्य एकवारम् औष्ण्यप्रदेशे अटनं करोतु। दिने कदाचित् द्विवारं त्रिवारमपि स्नानं करणीयं भवेत्। तथा स्वेदतः दुर्गन्धि, किमपि भोजनं क्रियते, भोजने कः पदार्थः तस्य दुर्गन्धि। ये मांसादिकं खादन्ति तेषां तु देहात् सर्वदा दुर्गन्धिरेव भवति। अतः ते किमपि किमपि स्प्रे सर्वं स्थापयन्तः भवन्ति दुर्गन्धिं नाशयितुं। यस्मात् यत्र पश्यामः दुर्गन्धि, नासिकातः वायुरागतश्चेत् दुर्गन्धियुक्तः, मुखाद् वायुः चेत् दुर्गन्धियुक्तः, समीपं गच्छामः चेत् दुर्गन्धियुक्तः। अतः देहः एव, देहादेव एषा स्थितिः भवति। अतः देहः तु मांसमयः। मांसः कीदृशः? मांसः इत्युक्ते कुतः, कस्मात् उत्पद्यते? तस्मात् अशुचिरेव, अपवित्रमेव इति। तथापि वयं देहमधिकृत्य किं किम् अभिमानं कुर्मः? अहं बहु सुन्दरः, बहु बलवान् अस्मि, बहु बुद्धिमान् अस्मि। अथवा काचित् महिला चेत् तद् विपरीतं चिन्तयति तथैव, अहं सुन्दरी, बुद्धिमती, एवं वा इति। एवं वयम् अभिमानं कुर्मः। किं प्रयोजनम् एतस्य अभिमानस्य?
महामूर्खता एव इति एतद् एवम् एतेन आत्मनः स्थूलदेहापि स्थूलदेहः अपि वैलक्षण्यं देहस्य अपि स्थूलदेहस्यापि अत्र करणीयम् अथवा आत्मनः स्थूलदेहः अपि वैलक्षण्ययुक्तः तत् उक्तम् इति ज्ञातव्यं भवति न चेत् आत्मनः स्थूलदेहस्यापि वैलक्षण्यम् उक्तं भवति अर्थात् आत्मनः वैलक्षण्यम् उक्तं चेत् येन देहेन सह तादात्म्यं क्रियते तस्यापि विलक्षणता भवति विपरीतं लक्षणम् उक्तं भवति तयोः ऐक्यम् इत्यादि ओम पूर्णमदः पूर्णमिदं पूर्णात् मुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम धन्यवादः स्वामिन्। ओम स्वामिन् मम